संस्कृतभारती आन्ध्रप्रदेशद्वारा वाल्मीकिरामायणस्य परिचयाय तथैव अध्ययनाय एकः विनूतनः कार्यक्रमः रामायण ओलिम्पियाड् इति नाम्ना क्रियते इति अत्यन्तम् उत्तमः विषयः। सर्वेपि एतस्मिन् भागं गृहीत्वा एतस्य प्रचारादिकं कृत्वा बहून् जनान् एतत् परीक्षानिमित्तं योजयामः चेत् अत्यन्तं लाभः भविष्यति। जनानां सरलतया उत्साहेन च रामायणस्य विषयान् ज्ञातुं तथैव संस्कृतस्य अधिक अध्ययनाय अपि एषः उपक्रमः अत्यन्तं लाभाय भवति इति चिन्तयामि। एतस्य कार्यक्रमस्य कृते सर्वविधाः शुभेच्छाः, अभिनन्दनानि कार्यकर्तॄणां कृते च। नमस्ते।